शिव अभिषेकस्तोत्र। ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मकद्नाय नमस्ते मकधातिने। कुमारगुरुवे नित्यं नीलग्रीवाय वेधसे विलोहिताय धूम्राय व्याधीनेन पराजिते। नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे। अचिन्त्याम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे। तप्तमानाय सलीले ब्रह्मण्याय जिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सत्याय भूतानां प्रभवे नमः। पञ्चवक्त्राय शर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रपादाय नमः साङ्ख्याय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरप्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा शस्त्रोपलब्धयै।